पश्यन्तात्मानवस्थितं चक्रो प्राकृतात्मानो न पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलं यच्छं रामसि यच्चाग्रो तत्तेजो विद्धि मामगौ कामाविश्वच भूतानि धारयादहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्पतिज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तवेद चाहं द्वावैमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि तस्माक्षर उच्यते उत्तमा पुरुष।